वासुदेवाय। ॐ श्रीकृष्ण परमात्मने नमः। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं। शशङ्खचक्रं सकीर्णकुण्डलं सलीलवस्त्रं सरसीरुहेक्षणं सहारवर्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम्। ॐ विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतपावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशर्वशिवस्थाणुर्भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभू शम्भुरादित्य पुष्कराक्षो महास्वनः अनादिनिधनो दाता विधाता दातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभो मरप्रभुः विश्वकर्मा मनुस्पष्टा स्तविष्टस्तविरो ध्रुवः अग्राह्य शाश्वत कृष्णो लोकिदाक्षप्रदर्शनः प्रभोगसिलगुन्दामा पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठश्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी तन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्श कृतज्ञकृतिरात्मवान् सुरेश शरणं शर्मा विश्वरेदा प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वाधिरच्युतः वृषाकपिलमेयात्मा सर्वयोगविनिःसृतः वसुर्वसुमना सत्यः समात्मा संनिधः समः अमोघकुण्डलीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बहुर्विश्वयोनिषु तिस्रवाः अमृतः शाश्वतः स्थाणुर्वरारोहो महातपाः सर्वः सर्वविद्वानुर्विश्वसेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षसुराध्यक्षो धर्माध्यक्षकृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्दंश्चतुर्भुजः राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनको विजयो जेदा विश्वयोनि पुनर्वसुः उपेन्द्रो वामनः प्रांशुरमोघः शुचिरूर्जितः अतीन्द्रसङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्य सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्सहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य बहु श्रीमान् अमेयात्मा महाधृतिः महेशासो महीभर्ता श्रीनिवासः सदां गतिः अनिरुद्धसुरानन्दो गोविन्दो गोविदापतिः मरीचिर्दमनो हंसः सुवर्णो भुजगोत्तमः हिरण्यनाभस्तुतः पद्मनाभः प्रजापतिः अमृत्युः सर्वदिक्सिंहः सन्दाता सन्धिमासिरः अजो दुर्मशनः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्य सत्य पराक्रमः
निमिषो निमिषस्तर्वी वाचस्पतिरुदारति अग्रणी ब्राह्मणी श्रीमन्न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः संप्रमर्दनः अहः संवर्तको वह्निर्धनिको धरणीधरः सुप्रसादा प्रसन्नात्मा विश्वदृक् विश्वविभुः सत्कृता सत्कृतः साधुर्जन्यो नारायणो नरः असंज्ञेयो अप्रमेयात्मा विशिष्टशिष्टकृत्यः सिद्धार्थ सिद्धसङ्कल्प सिद्धिदः सिद्धिसाधनः वृषाही वृषभो विष्णुर्विषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपा शिबिविष्टः प्रकाशनः ओजस्तेजो द्युतिधरः प्रकाशात्मा प्रतापनः कृष्णस्पष्टाक्षरो मन्द्रः चन्द्राशूर्भास्करद्युतिः अमृतांशुद्भवो भानु शशबिन्दुः सुरेश्वरः औषधं जगदस्येदु सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामप्रदप्रभुः युगादियुगावर्तो नैगमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रचिदनन्दजे इष्टो विशिष्टशिष्टेष्ट शिखण्डी नमुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्ववाहुर्महीधरः अच्युतः प्रतितः प्राणः प्राणदो वासवानुजः अपानिधिष्ठानः अप्रमत्तः प्रतिष्ठितः स्कन्दधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरशौर्यजनेश्वरः अनुकूलशतावर्ता पद्मी पद्मनिवेशनः पद्मनाभोरविन्दाक्ष पद्मगर्भशरीरवृत् महर्दो वृद्धात्मा महाशोगरुडध्वजः अतुलशरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीमान्यविजयः वीक्षरो रोहितो मार्गो हेतुर्दामोदरः सहः महीधरो महाभागो मेघमाणविदाशनः उद्भवक्षोभनो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परदी परमस्पष्टः तुष्टः पुष्टसुवेशनः रामो विरामो विरदो मार्गो नेयो नयो नयः वीरशक्तिमदां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवप्रदुः हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुरदोषजः युधुः सुदर्शनकालः परमेष्टि परिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावरस्ताणो प्रमाणं बीजमव्ययम् अर्थो नर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णस्तविष्टो भूधर्मयुगो महामगः नक्षत्रनेमि नक्षत्री क्षमसमीहनः यज्ञनिर्जो महेयश्चतुसत्रं सदा गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुहृदः सुमुखः सूक्ष्मः सुघोषः सुगतः सुहृत् मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनः स्ववशो व्यापी नैकात्मा नैककर्मकृत् वत्सलो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुद्धर्मगुद्धर्मी सतसक्षरमक्षरम् अविज्ञाता सहस्रांशुर्विदाता कृतलक्षणः गभस्तिनेमि सत्त्वस्था सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवकृद्गुरुः उत्तरोः बलिर्भोक्ता ज्ञानगम्य पुरातनः शरीरभूतविर्भोक्ता कपीन्द्रो भूरिदक्षिणः
सोमभूमृतभक्त सोमः पुरुजित्पुरुषोत्तमः विनयो जय सत्यसन्धो दाशार्कस्वस्त्वदाम्पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अमोनिर्नन्दात्मा महोदधिशयोदकः अजो महार्कस्वभाव्यो जितामित्रप्रमोदनः आनन्दो नन्दनो नन्द सत्यधर्मत्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिवरश्रीदशाध्यक्षो महाशृङ्गकृतान्तकृत् महावराहो गोविन्द सुषेणकनकाङ्गदी गुह्यो गभीरो गगनो गुप्तचक्रगदाधरः वेदस्वाङ्गोजितकृष्णो दृढसङ्घर्षणोच्युतः वरुणो वारुणो वृक्ष पुष्कराक्षो महामनाः भगवान् भगवानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसप्तमः सुरन्याखण्डपरशुर्दारुणो द्रविणप्रदः दिवस्पृः सर्वदृग्व्यासो वाचस्पतिरयो निजः त्रिसामा सामगः सामा निर्वाणं भेषजं विषये सन्न्यासकृच्छमशान्तो निष्ठा शान्तिपरायणः शुभाङ्गः शान्तिदस्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संशेता क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवासा श्रीवदी श्रीमदाम्बरः श्रीधर श्रीशा श्रीनिवास श्रीनिधि श्रीविवासः श्रीधर श्रीगर श्रेया श्रीमान् लोकत्रयाश्रयः स्वच्छस्वङ्ग सदानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिचिह्न संशयः उदीर्न सर्वदक्षुरः भूषयो भूषणो भूतिर्विशोकशोभनाशनः अर्चिष्मार्चितकुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथ प्रद्युम्नो मितविक्रमः कालनेमिनिहा वीरः शौरी शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशव केशिहा हरिः कामदेव कामपाल कामी कान्तकृतः नमः अनिर्देश बभुर्विष्णुर्वीरो नन्दो धनञ्जयः ब्रह्मण्यो ब्रह्मविद् ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्म विब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजो महोरगः महाक्रतुर्महायज्वा महायज्ञो महाकविः सव्यस्तव प्रियस्तोत्रं स्तुतिस्तोदारणप्रियः पूर्णपूरयिता पुण्य पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेधा वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाकविः सद्गति सत्कृति सत्ता सद्बोधि सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासासुयामुनः भूतवासो वासुदेव सर्वासु निलयो नरः दर्पः दर्पदो दृप्तो दुर्धरो दमराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्त शतमूर्ति शताननः एकोनैकसवकं लोकबन्धुर् लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गचन्दनाङ्गदिः वीरः विदाशैलचञ्चलः अमानी मानदो मान्यो लौकस्वामी त्रिलोकधृ सुमेधा मेधजोधन्यः सत्यमेधाधराधरः तेजो वृषो द्युतिधरः सर्वशस्त्रभृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदागजः चतुर्मूर्ति चतुर्बाहु चतुर्व्यूह चतुर्गतिः चतुरात्मा चतुर्भाव चतुर्वेद विदेकपात्
समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभांगो लोकसारंगस्तु बन्धुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजसनः शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्वभाग्येश्वरः महाव्रतो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो निलः अमृताशो मृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुवृतः सिद्धः शत्रुजित्सत्सुरावनः नेत्रोदोदुम्बरोशस्तः चाणुरागणशूदनः सहस्राक्षी सप्तजिह्वा सप्तैतः सप्तवाहनः अमोतिरनगो चिन्त्यो भयकृद्भयनाशनः अणुर्बृहत्स्थूलो गुणनिर्गुणो महान् अधृतस्वृतस्वास्य प्राङ्गांशो वंशवर्धनः भारवृत्कथितो योगी योगीशः सर्वकामतः आश्रमश्रवणक्षामा सुवर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमैरातमः अपराजितः सर्वसमो नियन्ता नियमो यमः सत्यवान् सात्विकः सत्य सत्यधर्मपरायणः अभिप्राय प्रियारोग प्रियकृत्प्रीतिवर्धनः विहाय सकलज्योति सुरुचिर्बुधो विभो रविर्विलोचन सूर्य सवितारविलोचनः अनन्दो भोक्ता सुगतो नैकजो व्रजः अनिर्विण्णः सदामशी लोकाधिष्ठानमद्भुतः सनातनतमः कपिलः कपिलव्ययः स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः अरकुण्डली चक्री विक्रमोर्जितशासनः शब्दादिगः शतसः शिशिरः सर्वरीकरः अक्रूरपेशलो दक्षो दक्षिणाक्षमिनाम्बरः विद्वद्गमो वेदभय पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्दरूपो नन्दश्रीद्वदमन्योर्मयापहः चतुर्षो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भुर्भुवो लक्ष्मी सुविदो रुचिराङ्गदः जननो जन्म जन्मादिर्भीमो भीमपराक्रमः आधारनिलयो दाता पुष्पहास प्रजागरः ऊर्ध्वगसत्पदाचार प्राणद प्रणवपणः प्रमाणं प्राणनिलय प्राणजीवनः तत्त्वं तत्त्वविदेगात्मा जन्म मृत्युजरादिगः भुर्भुवः स्वस्वरुस्तार सविता प्रपितामहः यज्ञो यज्ञपरियज्ञो यज्ञाङ्गो यज्ञवाहनः यज्ञगुह्यज्ञसाधनः यज्ञान्दगृद्यज्ञगुह्यमन्नमानाद एव च आत्मयोनि स्वयं जातो वैखानसामगायनः देवकी नन्दनः स्रष्टा क्षितीशः पापनाशनः शङ्खबिन्नन्दकी चक्री साधनगदाधरः रतनागपाणिरक्षोभ्यः सर्वप्रकरणायुधः संगप्रणायुध ओम नमः इति वनमाली गिरीशानी शंगी चक्री च नंदगी श्रीमन्नारायणो विष्णु वासुदेवो अभिरक्षतु वनमाली गिरीशानी शंगी चक्री च नंदगी श्रीमन्नारायणो विष्णु वासुदेवो अभिरक्षतु वनमाली गिरीशानी शंगी चक्री च नंदगी श्रीमन्नारायणो विष्णु वासुदेवो नमोस्तुते श्रीराम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने।